आज मैं चलता हूँ आपकी मुलाकात एक संस्कृत शिक्षक से कराने के लिए कि किस तरह हम संस्कृत भाषा को बचा सकते हैं। आइए मिलते हैं। जी नमो नमः। नमो नमः। स्वागतमस्ति। स्वागतं। कोऽपि श्लोकः असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवर शाखा लेखनी पत्रमुर्वी लिखति यदि गिरित्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति। सुन्दरं। संस्कृतभाषा सरला भाषा अस्ति, परन्तु जनाः कथयन्ति यत् एषां भाषा एतद् भाषा कठिनम् अस्ति। भवान् किमर्थं विचार्यते? महोदय, भाषायाः मुख्यरूपेण मुखद्वयमस्ति। एकमस्ति सम्भाषणभाषा, एकमस्ति साहित्यभाषा। साहित्यिकभाषा तु प्रौढा भवति, कठिना भवति, किन्तु सामान्यवार्तालापस्य भाषा तु अत्यन्तं सरला भवति। संस्कृतमपि द्विविधमस्ति, साहित्यिकं पुनः वार्तालापस्य भाषा। सम्भाषणयुक्तभाषा अत्यन्तं सरला अस्ति। संस्कृतं नैव क्लिष्टा न च कठिना इति भाषा अस्ति। यदि व्यवहारपथे निरन्तरं भाषा भवति तर्हि सा भाषा सरला भवति। संस्कृतभाषा सरला भवति, व्याकरणदृष्ट्या भाषा कठिनं, किन्तु व्यावहारिकरूपेण संवादस्वरूपेण एतत् भाषा सरला अस्ति, मधुरा अस्ति, कर्णप्रिया अस्ति। बहूनि गीतानि अपि सन्ति। सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना, नैव क्लिष्टा न च कठिना। संस्कृतभाषा सरला, सरसा, सुबोधा अस्ति, कठिना नास्ति, अत्यन्तं सरला अस्ति। व्याकरणपक्षं भिन्नमस्ति, व्यवहारिकपक्षं भिन्नमस्ति। यदि निरन्तरं सम्भाषणं क्रियते तर्हि भाषा तु सर्वाः अपि सरलाः एव भवन्ति, न तु कठिनाः। न तु कठिनं, उचितं। संस्कृतभाषा उत्तराखण्डराज्यस्य द्वितीयराजभाषा अपि घोषितवान्। एतत् विषये भवान् किं सोचति? उत्तराखण्डं भारतस्य प्रथमं राज्यं, यस्य द्वितीयराजभाषा संस्कृतं घोषिता। अनन्तरं हिमाचलप्रदेशेन अपि द्वितीयराजभाषा संस्कृतं कृता अस्ति, किन्तु प्रथमम् उत्तराञ्चलप्रदेशेन कृता। एतेन वस्तुतः बहु लाभः अपि अस्ति, किन्तु यावती आवश्यकता आसीत् तावत् कार्यम् इदानीं न अभवत्। यदा शनैः शनैः सर्वकारः अपि ध्यानं ददाति तदा विभिन्नकार्यालयेषु संस्कृत अनुवादकानां नियुक्तिः भवितुमर्हति। सर्वप्रथमम् इदानीं वयं यदि सकारात्मकं पक्षं पश्यामः, सर्वत्र कार्यालयानां पट्टिकाः संस्कृतेन इदानीं लेख्यमानाः सन्ति। बहुत्र स्थानानां नामानि संस्कृतेन लिख्यन्ते, बहुत्र मार्गाणां नामानि अपि संस्कृतेन लिख्यन्ते। तो सर्वकारस्य प्रयासः अस्ति। एतेन प्रयासेन सह सामान्यजनानाम् अपि यदि प्रयासः भवति तर्हि निश्चयेन अस्माकं द्वितीयराजभाषा अत्र प्रगतिं प्राप्स्यति। जनानां कृते अपि अत्र उद्योगस्य अवसरः अपि संस्कृते प्राप्तुं वयं शक्नुमः। भवान् कथयति एतद् भाषा रोजगार प्रदातुं समर्थ? जी निश्चयेन। यदि किमस्ति, जनाः यदि संस्कृते बहूनां धारणा अस्ति यत् संस्कृतं केवलं ब्राह्मणानां भाषा अस्ति, किन्तु तथा नास्ति। कर्मकाण्ड भिन्नविषयः अस्ति, संस्कृतं भिन्नविषयः अस्ति। यदि संस्कृते सामान्यजनाः अपि यदि अध्ययनं कुर्वन्ति, संस्कृते बहु ज्ञानमस्ति,
बहु विज्ञानमस्ति, किन्तु तस्य अनुसन्धानं तस्य पुनः आनयनं तस्य बहु दुष्करमस्ति। यदि सामान्यः अपि जनः संस्कृतं पठति, संस्कृते अनुसन्धानं करोति, संस्कृते यद् विज्ञानमस्ति तस्य यदि बहिरानयनं भवति, तेन पुनः अवसराः जनानां कृते उद्योगस्यापि भविष्यन्ति। इदानीं वयं पश्यामः रसशास्त्रं, विमानशास्त्रं, चिकित्साशास्त्रम् एवं सर्वाणि अपि शास्त्राणि संस्कृते सन्ति। ज्ञानं निहितमस्ति, किन्तु पाठकाः न सन्ति, शोधच्छात्राः न सन्ति। यदि ते पाठकाः शोधच्छात्राः भवन्ति तर्हि तत् ज्ञानं बहिः आगच्छति, लोकाय तद् ज्ञानं समर्पितं भविष्यति। इदानीं सामान्य उदाहरणं वयं पश्यामः। एकः स्वामी रामदेवः पतञ्जलेः योगशास्त्रेण पुनः चिकित्सा आयुर्वेदचिकित्साकारणात् समग्रे अपि विश्वे सः ख्यातिं प्राप्तवान् अस्ति। न केवलं ख्यातिं प्राप्तवान्, अपि तु सः संस्कृतछात्रः, किन्तु सः संस्कृतं पठित्वा इदानीं तस्य सकाशे 500 अधिकाः वैज्ञानिकाः कार्यं कुर्वन्ति, अनुसन्धानं योग आयुर्वेदविषये कुर्वन्ति। इदानीं सः लक्षशः जनानां कृते सः उद्योगं रोजगार यदि वदन्ति सः दत्तवान् अस्ति। तर्हि संस्कृते सामर्थ्यमस्ति, किन्तु तत् सामर्थ्यं बहिः आनेतुं कश्चन एतादृशः जनः आवश्यकः, यः तस्य ज्ञानस्य बहिरानयनं कुर्यात्, पुनः तस्य बहिः जगति प्रसारणं कुर्यात्। तो सम्भावनाः तु बहवः सन्ति। सम्भावना अधिकम् अस्ति। एतत् विषयमपि आयाति यत् कम्प्यूटर् विषये, सङ्गणकविषये संस्कृतभाषा सर्वोत्तम भाषा अस्ति। जी, बहु पूर्वं नासा मध्ये यः वैज्ञानिकः आसीत्, एकं डॉक्टर रिक्ब्रिक् इति एकः वैज्ञानिकः आसीत्, तेनेव सर्वप्रथमं एतत् कथितं यद् संस्कृतं सङ्गणकस्य कृते, कम्प्यूटर् कृते बहु सरला भाषा अस्ति। तस्य कारणमपि भिन्नमस्ति। तत्र किमस्ति, संस्कृते या रचना अस्ति, वाक्यरचना, सा तु अद्वितीया अस्ति। तत्र कर्ता कर्म क्रिया यस्मिन् कस्मिन् अपि स्थाने भवतु, तेन अर्थस्य व्युत्क्रमः न भवति। यथा अहं वदामि, बालकः पाठं पठति, पठति पाठं बालकः, पाठं पठति बालकः, यथा कथञ्चित् अपि वदन्ति चेदपि तस्य तत्र व्यत्यासः न भवति, अर्थस्य परिवर्तनं न भवति। अन्यभाषासु तथा नास्ति। आङ्ग्ल इंग्लिश् भाषायां यदि एवं परिवर्तनं क्रियते तर्हि न शक्यते। तु अनेन कारणेन एव ते उक्तवन्तः यत् संस्कृतं सङ्गणकस्य कृते उपयोगी अस्ति। पुनः तस्य मुख्यं कारणं तु अस्ति संस्कृतस्य शब्दसम्पदा। संस्कृतस्य एकैकः अपि धातुः सहस्रशः शब्दानां निर्माणं कर्तुं क्षमः अस्ति। संस्कृते सामान्यतः 2000 धातवः सन्ति। एकैकः अपि धातुः सहस्रशः शब्दानां निर्माणं करोति। तो अत्र असङ्ख्यानां शब्दानां सामर्थ्यमस्ति संस्कृते। अन्यभाषासु तथा शब्दसामर्थ्यं नास्ति। तो अतः कम्प्यूटर् कृते अपि एषा भाषा उत्तमा इति उक्तमस्ति वैज्ञानिकः। एकस्मिन् स्थाने मया अपठत् यत् संस्कृतभाषायां सर्वाधिकशब्दानां सन्ति। आङ्ग्लभाषा, हिन्दीभाषा, अन्यभाषा इदानीं शब्दानि नास्ति। संस्कृतभाषायां सर्वाधिकं शब्दं विश्वे सन्ति। आम्, विश्वे संस्कृते सर्वाधिकशब्दाः सन्ति। तस्य कारणमेव तस्य धातवः सन्ति। 2000 धातवः ये उपलब्धाः धातवः सन्ति। अन्ये धातवः ये लुप्ताः तद् न जानीमः, किन्तु इदानीं सामान्यतः 2000 धातवः इदानीं संस्कृते यत् पठ धातुः, भू धातुः, गम धातुः एतादृशधातवः सन्ति। एकैकः अपि धातुः शब्दनिर्माणे साहाय्यं करोति। अन्यभाषासु एषा स्थितिः नास्ति। अतः संस्कृते एतत् शब्दसामर्थ्यं बहु अधिकमस्ति। पुनः अस्माकं यद् साहित्यमस्ति तस्य अपि विशालः भण्डारः अस्ति। एकैकः अपि महाग्रन्थः, एकैकमपि शास्त्रं, यथा वयं पश्यामः महाभारतमेव, तत्र 100 श्लोकाः सन्ति। एवं सप्तशती अस्ति। एवं वेदाः सन्ति, पुराणानि सन्ति, 18 पुराणानि, 18 उपपुराणानि, शास्त्राणि, 6 शास्त्राणि, एतादृशग्रन्थाः, तेषु निहितं ज्ञानं, तेषु निहितं शब्दसामर्थ्यम्, एतस्मात् कारणात् एव संस्कृतस्य शब्दसामर्थ्यं जगति अन्यभाषाणामपेक्षया अधिकमस्ति। संस्कृतभाषायां संस्कृतसाहित्ये
एकं प्रसिद्धं पत्रमस्ति राजा भोज द्वारा लिखितं मुञ्जेन प्रति। राजा भोजः मुञ्जं प्रति पत्रं लिखितवान्। इत्युक्ते तस्य मूलार्थः तु एवमपि अस्ति यत् लोभः पापस्य कारणमस्ति। लोभं कृत्वा कश्चनपि लाभः नास्ति। सः वदति पत्रे, मान्धाता च महीपतिः कृतयुगालङ्कारभूतो गता सेतुर्येन महोदधौ विरचितः क्वासौ दशास्यान्तकः अन्ये चापि युधिष्ठिरप्रभृतय याता दिवं भूपते नैकेनापि समं गता वसुमती नूनं त्वया यास्यति। बहवः राजानः रामः रावणः मान्धाता इत्यादयः जगति जाताः, किन्तु केनापि सह एषा पृथिवी न गता। अतः लोभं कृत्वा कोऽपि लाभः नास्ति। वयं सामान्यतया जीवनयापनं कुर्मः, सुखेन जीवनं यापनं कुर्मः, लोभेन किमपि कारणं नास्ति इति तस्य भावः। उचितं। संस्कृत अति मधुरमस्ति यत् कथयन्ति वाण्येकसमलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम्। संस्कृत साहित्ये बहु ज्ञान अस्ति यत् डॉक्टर कलाम साहब अपि कथ्यन्ते। ज्ञानं तु बहु अस्ति। संस्कृते निहितं विपुलं साहित्यमस्ति, विपुलः भण्डारः अस्ति, किन्तु इदानीं जनानां रुचिः संस्कृतं प्रति नास्ति। तस्य कारणं तु बहुविधानि सन्ति, ऐतिहासिककारणानि सन्ति, सामाजिककारणानि सन्ति, किन्तु एकं मुख्यं कारणं जनानां मध्ये एकः भावः संस्कृतं कठिनं। तो सर्वप्रथमम् एषः भावः जनानां मनसि न भवेत्, एतस्य भावस्य निराकरणं करणीयमस्ति। संस्कृतं कठिनं नास्ति, कठिनं नास्ति तदर्थं सामान्यजनः अपि संस्कृतं वदेत्। तदर्थं बहूनि सङ्घटनानि अपि संस्कृतक्षेत्रे कार्यं कुर्वन्ति। संस्कृतभारती अपि एकं सङ्घटनमस्ति, यः इदानीं विश्वप्रसिद्धं सङ्घटनमस्ति। भारते सर्वेषु राज्येषु तस्य कार्यमस्ति। तस्य मुख्यं कार्यमस्ति घण्टाद्वयं प्रतिदिनं 10 दिवसेषु संस्कृतेन सम्भाषणं पाठनीयं। 10 दिवसेषु सामान्यः अपि निरक्षरजनः अपि संस्कृतेन वक्तुं शक्नोति। मम नाम गिरीशः, भवतः नाम किम्? एवं प्रकारेण सामान्य सम्भाषणमाध्यमेन संस्कृतभारते पाठयति। निरक्षरजनः अपि, सामान्यः कृषकः, सामान्यकुली, वैद्यः, निरक्षरः साक्षरः वा यः कोऽपि यदा सम्भाषणं पठति तर्हि तस्य भावः ओ संस्कृतं सरलमस्ति इति आगच्छति। अतः यद् साहित्यमस्ति, यद् ज्ञानमस्ति, तस्य बहिरानयनं तु भविष्यति सम्भाषणं। सम्भाषणमाध्यमेन शास्त्रपर्यन्तम् इति संस्कृतभारत्याः लक्ष्यं। सम्भाषणम् एकं सोपानमस्ति, शास्त्रपर्यन्तम् अस्माकं गमनमस्ति। शास्त्रे तु निहितं ज्ञानं यदस्ति तत् प्राप्तुम् अस्माकं प्रयासः भवति। उत्तराञ्चल संस्कृत अकादमी अपि प्रयासं करोति। विगतवर्षे 2 ग्रामाः संस्कृतग्रामाः, एकः चमोली जनपदे, अन्य कुमाऊं मण्डले। तस्मिन् के नाम सन्ति? उत्तराखण्ड संस्कृत अकादमी द्वारा 5-7 वर्षपूर्वम् एषा योजना कृता अस्ति। ग्रामद्वयम् आसीत्। एकं तु चमोली जनपदे किमोठा ग्रामः, पुनः बागेश्वर मध्ये भन्तोला ग्रामः। ग्रामद्वये अपि ते शिक्षकाणां नियुक्तिं कृतवन्तः अस्थायीरूपेण। ते शिक्षकाः तत्र गत्वा जनानां सामान्यजनानां कृते सम्भाषणस्य पाठनं कृतवन्तः। अधुना अपि तत्रत्य जनाः, सामान्यजनाः अपि संस्कृतेन सम्भाषणं कर्तुं शक्नुवन्ति। अग्रे अपि उत्तराखण्ड संस्कृत अकादमी इदानीं बहूनां ग्रामाणां घोषणां कृतवती अस्ति। तत्र अस्माकम् एषः देहरादून् जनपदस्य रामनगर डाण्डा ग्रामः अपि अस्ति।
इदानीं तेषां योजनायां कार्यं चलति कदा भविष्यति अग्रे तत्तु ते एव जानीयुः किन्तु तेषां कार्यक्रमः अग्रे अस्मिन् विषये भविष्यति इति निश्चयेन। संस्कृतभाषायां छन्दानां महत्त्वमपि अत्यधिकम् अस्ति। बहवः छन्दाः उपेन्द्रवज्रा इन्द्रवज्रा मालिनी अनुष्टुप् छन्दाः संस्कृतसाहित्यविद्वान् बहवः कार्यम् अकरोत्। कश्चित् श्लोकः भवान् कथयति? बहून् पूर्वं तु छन्दशास्त्रमेव पिङ्गलस्य बहु वैशिष्ट्यपूर्णमस्ति। छन्दसि एकं तु पठनस्य आनन्दः भिन्नः भवति। छन्दसापि वर्णनं प्रकृतिप्रेम अपि। तत्र शकुन्तलाविषये तत्र स वदति कि पातुं न प्रथमं व्यवस्यति जलं युष्माश्वपीतेषु या नादत्ते प्रियमण्डनापि भवतां स्नेहेन या पल्लवम् आद्येवः कुसुमप्रसूतिसमये यस्याभवत्युत्सुकाः सेयं याति शकुन्तला प्रतिगृहं सर्वैर्नुज्ञायतां प्रकृतिप्रेम अपि कीदृशा छन्दसा कविना कृतमस्ति। एतादृशः श्लोकाः अपि बहवः सन्ति। अन्य अपि कोऽपि श्लोकः यः मधुरम् एकः अपि भवान् अकथयत्। एतत् संस्कृतभाषायाः मूलमन्त्रः संस्कृतभारत्याः तु ध्येयमन्त्रः एव अस्ति। ध्येयमन्त्रः अस्ति पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। एषः ध्येयमन्त्र एव। अहं सर्वदा संस्कृतं पठामि संस्कृतेन वदामि। एतादृशः मन्त्रः अपि संस्कृतभारत्याः अस्ति। संस्कृते अष्टकाः अस्ति। ते अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं यथा सर्वत्र मधुरमपि मधुरम्। आं मधुराष्टकमपि अस्ति। अधरं मधुरं वदनं मधुरं हृदयं मधुरं नयनं मधुरं गमनं मधुरं चरणं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरम्। एवं मधुराष्टकम् अपि अस्ति। कुत्रचित् दोषः अपि जातः स्यात् मन्ये। तो बहु संस्कृतं मधुरं कर्णप्रियं तु अस्ति एव। कर्णप्रियं तु अस्ति। कर्णप्रियं मधुरं सरलमपि अस्ति किन्तु अद्य व्यवहारे नास्ति। भवान् अन्तिमः कोऽपि मधुरश्लोकः अन्यश्लोकः एक अन्य अपि कोऽपि श्लोकः भवान् कथयति? श्लोकं तु अहं एवं संस्कृतजगति बहवः श्लोकाः सन्ति एव। श्लोकः अथवा गीतं विद्यामनवद्यामधिगन्तुं सततं यत्नं कुरु श्रद्धा परिपृच्छा सहितं सम्पद्यते नवीना यदि सम्पदेव नष्टा किं पारये मया तान् पुनरानेतुं दिवसान् जागृतिः समासाद्या ज्ञानभूतिरानेया जागृतिः समासाद्या ज्ञानभूतिरानेया राजा निज राज्ये नुतिनति पूजां लभते। अत्र वैशिष्ट्यमपि अस्ति यत् राजा तु स्वक्षेत्रे एव पूज्यते किन्तु विद्वतः सर्वत्र पूज्यते। राजा निज राज्ये नुतिनति पूजां लभते
विदुषे काशीमा सारस्वत साम्राज्ये विद्याधर वीरो नरलोकं जयति च सुरलोकम् पंडितो जनो हि लोके वन्द्यते हृदा ज्ञानकिरणभानुरेशो भासते सदा विद्यामनवद्यामधिगन्तुं सततं यत्नं कुरु श्रद्धा परिपृच्छा सहितं सम्पद्यते नवीना यदि सम्पदेव नष्टा किं पारये मया तान् पुनरानेतुं दिवसान् जागृतिः समासाद्या ज्ञानभूतिरानेया जागृतिः समासाद्या ज्ञानभूतिरानेया। धन्यवाद, बहु सुंदरम। नमो नमः, पुनः मिलामः। नमो नमः, पुनः मिलामः। ये संस्कृतं पठितुम् इच्छन्ति ते भवतः माध्यमेन अस्माकं सम्पर्के भवन्तु। इदानीं ग्रीष्मकाले अपि सम्भाषणवर्गाः भविष्यन्ति जून् मासे, तु तदर्थमपि जनानां कृते अवसरः भविष्यति, प्रचारः प्रसारः अस्माकं पक्षतः भविष्यति। जनानां स्वागतमस्ति संस्कृतसम्भाषणं पठितुं। धन्यवादः। धन्यवाद। तो साथियों, आज मैंने आपकी मुलाकात कराई संस्कृत के विद्वान शिक्षक गिरीश चंद्र तिवारी जी से। तो आप भी संस्कृत भाषा में वार्तालाप करने का प्रयास करें